अथ षष्ठः सर्गः। सनिकामं विमानेषु निषण्णः कामरो वधृते विचचार पुनर्लङ्कां लाघवेन समन्वितः आससादास लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् रक्षितं राक्षसैर्घोरैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैस्तोरणैर्हेमभूषितैः विचित्राभीष्टकक्षाभिर्द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैश्चन्दनयायिभिः सिंहव्याघ्रत्तनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं परात्यसनभाजनम् महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् मुक्ताभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनम् वराभरणसम्भ्रातैः समुद्रस्त्वनन्निस्त्वनम् तद्राजगुणसम्पन्नं मुख्यश्चागुरुचन्दनैः महाजनैः समाकीर्णां सिंहैरिव महद्वनम् बेरीमृदङ्गाभिरतं शङ्खघोषनिनादितम् निर्चार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निष्पनं महात्मनो महाद्वेष्मा महारत्नपरिच्छदम् महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजाश्वरथसङ्कुलम् लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणश्च समीपतः गृहाद्गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः प्रहस्तश्च निवेशनम् ततोऽन्यत्प्लुप्लुवे वैश्वा महापार्श्वश्च वीर्यवान् अथ मेघप्रतीकाशं कुम्भकर्णनिवेशनम् विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरश्च च गृहं विरूपाक्षश्च चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रदंष्टंश्च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजः सारणश्च च धीमतः तथा चेन्द्रजितो वेश्मा जगाम हरियूथपः जम्बुमालेषु मालेश्च जगाम हरिसत्तमः रश्मिकेतोश्च भवनं सूर्यकेतोस्तथैव च वज्रकायश्च तथा पुप्लुवे स महाकपिः धूम्राक्षस्य च सम्पातेर्भवनं मारुतात्मजः विद्युद्रूपस्य भीमश्च घनस्य विघनस्य च शुकनासस्य वक्रस्य शठस्य विकटस्य च ब्रह्मकर्णस्य दंष्ट्रस्य रोमसस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य नादिनः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च
कषालस्य पिशाचस्य शोणिताक्षस्य चैव हि भवनं क्रममाणः क्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् रावणस्योपशायन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसेर्विकृतेक्षणाः शूरमुद्गरहस्ताञ्च शक्यतोमरधारिणीः ददर्श विविधान् गुल्मान् तस्तरक्षपते गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् शितांश्चैव हरिंश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निश्चितान् गजशिक्षायामैरावतसमान्युधिये निहन्तॄन् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतश्च यथा मेघान् श्रवतश्च यथा गिरीन् मेघसन्तनिर्घोषान् दुर्धर्षान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालपरिच्छन्नास्तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सवकपिर्मारुतात्मजः रथागृहाणि चित्राणि शस्त्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं महोरस्थानसङ्कुलम् ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालसमन्ततः धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराजास तद्वेश्म रश्मिमानिव रश्मिभिः जामोनदमयान्येन शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूथपः मध्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसम्बाधं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निनदेन च बुदन्तरघोषैश्च घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं श्रीरत्नशतशङ्कुलम् सुव्यूढकक्षं हनुमान् प्रविवेश महागुहाम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे षष्ठः सर्गः।